हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रेघातश्वामरुताः प्रश्निमातरा शुभं यावानो वेदति घोषगमायः अग्निर्दिव्यामनवासोर्जतक्षसो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैस्तुष्टवाग्गं स्वस्तनो विर्वशि महिदेवहितं यदायुः शतमेनो शरदो अन्तिदेवा यत्रारस्यग्राजरसं धनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिकृताय ग्रन्थोः आदिर्तिर्द्योरदितिरन्तरिक्षवादितिर्माता सा पिता सा पुत्राः विश्वे देवा आदितिः पञ्च जना आदितिर्जातमादितिर्जानितवम् द्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगं शान्ति शान्तिरेव शान्ति श्यामा शान्तिरेधे यतो यतः हि ततो अभयं गुरु शन्नः कुरु प्रजाभ्यो भयन्नः विश्वानि देव सवितुर्धुरितानि पराशुभ यद्भद्रं तन्न आशुभ गणानान्त्वा गणपतिं हवामहे प्रियाणान्त्वा प्रियपतिं हवामहे निधीनान्त्वा निधिपतिं हवामहे वसो मम आहमजानि गर्भधावत् त्वमजासि गर्भधाम अम्बे अम्बिके अम्बालिके कस्याना सा स्वक्तशसुभद्रिकां गाम्भीरभाषिणीं सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः विघ्नमस्तु मङ्गलमूर्ति नमः गणेशाम्बिकाभ्यां नमः अक्षतपुष्पं समर्पयामि।